डीडी न्यूज। अभिवादये, अहमस्मि नारायण दत्तमिश्रः। अत्र भवतां स्वागतम् एतस्मिन् डीडी न्यूज़ वार्ता प्रसारणे। आदौ प्रमुखाः वार्ताः। डोनाल्ड ट्रम्प इत्यसौ अद्य संयुक्तराज्य अमेरिकादेशस्य 47 संख्याकेन राष्ट्रपतिरूपेण शपथं गृह्णीयात्। विदेशमन्त्री डॉ एस जयशंकरः शपथग्रहणसमारोहे भवेदुपस्थितः। गाजा संघर्षविरामसन्धेः अनुवर्तनस्य प्रथमे दिने ह्यः इस्राएलदेशेन 90 संख्याकानां पैलेस्टीन बन्धकानां मुक्तिः विहिता। तेषां च बन्धकानां स्वस्वपरिवारजनैः सह भावविह्वलतापरं जातं मेलनम्। विश्वार्थिकमञ्चस्य समुपवेशनम् अद्य प्रभृति दावोस नगरे प्रारभ्यते। केंद्रीय मंत्री अश्विनी वैष्णवः भारतस्य प्रातिनिध्यं कुर्यात्। भारतीय पुरुष महिला दलाभ्यां खो खो क्रीडायाः विश्वचषक प्रतियोगितायां स्वायत्तीकृता वैजयन्ती। प्रधानमन्त्रिणा नरेन्द्र मोदिना विहितं दलद्वयस्य विशेषाभिनन्दनम्। अद्य दिल्ली विधानसभा निर्वाचनम् आलक्ष्य नामाङ्कन प्रत्यावर्तनार्थम् अन्तिमः दिवसः। भाजपा आप इत्येते दले समेत्य सर्वैः दलैः तावत् निर्वाचनप्रचारार्थं स्वपूर्णशक्तिः अस्ति संयोजिता। राहुल गान्धी कुर्यात् निर्वाचनप्रचारपरां मार्गीयां जनसभाम्। साम्प्रतं वार्ताः विस्तृतीकृताः। डोनाल्ड ट्रम्प इत्यसौ अद्य संयुक्तराज्यामेरिकादेशस्य 47 संख्याकेन राष्ट्रपतित्वेन शपथवचनं गृह्णीयात्। तत्र तापमाने 0-6 डिग्री सेल्सियस् मिततः अपि नैयून्यं सम्भाव्यते। अतः ईदृश्यां परिस्थित्यां शपथग्रहणं राजधान्याः रोटुण्डा इत्यत्र आच्छन्नस्थले आयोज्येत। शपथग्रहण समारोहः भारतीय समयानुसारं तावत् रात्रौ 8:30 समारभेत। समारोहे राष्ट्रपतिः जो बाइडेन इत्यसौ, जिल बाइडेन इत्येषा च, पूर्वराष्ट्रपतिः बिल क्लिंटन इत्यसौ, पूर्वराष्ट्रपतिः च जॉर्ज डब्ल्यू बुश इत्यसौ, पूर्वराष्ट्रपतिः बराक ओबामा इत्यसौ अपि सहभागं कुर्युः। भारतस्य प्रातिनिध्यं तावत् विदेशमन्त्री डॉ सुब्रह्मण्यम जयशंकरः विदध्यात्। संयुक्तराज्यामेरिकादेशस्य राष्ट्रपतेः जो बाइडेन इत्येतस्य राष्ट्रपतित्वेन कार्यकालः अद्य समाप्यमानः। इतः पूर्वं जो बाइडेन इत्यसौ संयुक्तराज्यामेरिकादेशस्य राष्ट्रपतिरूपेण स्वीयम् अन्तिमं सम्बोधनं विहितवान्। स्वप्रशासनस्य उपलब्धिः ख्यापयन् बाइडेन इत्यसौ संसूचितवान् यत् नेटो इत्येतस्य सैन्यसङ्घटनस्य ध्रुवीयशक्तेः दृढीकरणं, भुशुण्डी सुरक्षाविधीनां सपरिष्कारं प्रवर्तनम् अथ वृद्धेभ्यः अल्पमूल्ये औषधिप्रदानं च तदीयप्रशासनस्य काश्चन विशिष्टाः उपलब्धयः सन्ति इति। स्वकीये अन्तिमे भाषणे जो बाइडेन इत्यसौ सबलं संसूचितवान् यत् इस्राएल हमास समूहयोः मिथः युद्धविरामक्रमे बन्धकमोचनप्रकरणे च सहमतिं कारयितुं संयुक्तराज्यामेरिकादेशस्य प्रशासनेन सततं 8 मासान् यावत् वार्ता कृता इति। 55तमस्य विश्वार्थिकमञ्चस्य समुपवेशनं दावोस नगरे अद्य प्रभृति प्रारभ्यते। अत्र उच्चस्तरीयप्रतिनिधिमण्डलं भारतपक्षतः अपि गच्छति, यत्र केन्द्रीयमन्त्री अश्विनी वैष्णवः भारतस्य प्रातिनिध्यं कुर्यात्। अदानी समूह विषये प्रतिवेदनं प्रकाश्य विवादास्पदत्वं भजमानः हिंडनबर्ग इत्येषः समवायः पिहितः जायते। समवायस्य एतस्य संस्थापकः नाथन एंडरसन इत्यसौ कतिपयदिवसेभ्यः पूर्वमेव एतस्मिन् विषये समुद्घुष्टवान्। तावत् भाजपा इत्येतद्दलीयः नेता रविशङ्करप्रसादः हिंडनबर्ग समवायस्य जातप्रायपिधानविषयम् अभिलक्ष्य साक्षेपं कथितवान् यत् राहुल गान्धिः अपि तेन समवायेन सदृशमेव
प्रायः व्यवहारं करोति इति। असत्यस्य भ्रमस्य च प्रसारकभूतस्य राहुल गान्धेः हिण्डनबर्ग समवायस्य च विषये सर्वतः सत्यम् अग्रे आगतमेव इति। माननीय राहुल गांधी, आप विपक्ष के नेता हैं संसद में। इंडियन स्टेट का मतलब समझते हैं आप? क्या आप उससे लड़ने की बात कर रहे हैं? हिंडनबर्ग अपनी दुकान बंद कर रहा है तो क्या राहुल जी उसकी दुकान का ठेका आपको मिल गया है क्या? मैं बहुत जिम्मेदारी से कह रहा हूं, इंडियन स्टेट के खिलाफ गैर जिम्मेदाराना हरकत कौन करता है? हिंडनबर्ग करता है। हर संसद के चुनाव सत्र के पहले एक रिपोर्ट आएगी, हंगामा बनेगा, टीवी डिबेट कराई जाएगी और उसको इश्यू बनाया जाएगा। दिल्ल्यां फेब्रुवरी मासस्य 5मे दिनाङ्के विधानसभा निर्वाचनस्य मतदानं भविष्यति। यथा यथा निर्वाचनतिथिः समीपमागच्छति तथा तथा निर्वाचनगतोत्साहः वर्धमानः अनुभूयते। दिल्ली विधानसभा निर्वाचनमालक्ष्य नामाङ्कनानां प्रत्यावर्तनाय अन्तिमदिनाङ्कः तावत् जनवरी मासस्य 20 दिनाङ्कः अर्थात् अद्य अस्ति। एतन्मध्ये तावत् सर्वैः दलैः स्वस्वपक्षे जनतां विधातुं प्रबलतया सोत्साहं प्रचारकार्याणि सम्पाद्यमानानि सन्ति। अद्य राहुल गान्धेः मार्गीयं जनसभा समायोजनं कुर्यात्। अपरत्र प्रधानमन्त्री नरेन्द्र मोदी भाजपा इत्येतद्दलार्थं जनवरी मासस्य 22तमे दिनाङ्के मेरा बूथ सबसे मजबूत इत्याख्यस्य नाम मम मतदानप्रकोष्ठः सर्वतः दृढः इत्यस्य कार्यक्रमस्य माध्यमेन दिल्लीगतनिर्वाचनरणनीतिविषये विचारान् संविभाजयिष्यति। मुंबई नगरे समायोजिते 21तमे पालखीवाला स्मृति व्याख्यानसत्रे विदेशमन्त्री डॉक्टर सुब्रह्मण्यम जयशंकरः अवदत् यत् पाकिस्तानम् एकः तादृशः कर्करोगः अस्ति यद्धि स्वीयसमाजाय एव हानिं जनयति। तेन स्पष्टीकृतं यत् पाकिस्तानस्य सीम्नि आतङ्कवादविवर्धिकाः दुर्नीतयः साम्प्रतं तस्य राजनीतिकतन्त्रमपि प्रभावयन्त्यः सन्ति। तदीयाः नीतयः तदर्थमेव हानिकराः सिद्ध्यन्ते। अधुना अपि पाकिस्तानम् आतङ्कवादवर्धिनीभ्यः नीतिभ्यः पृथक् स्थातुं शक्नोति इति। अथ महाकुम्भसम्बद्धा वार्ता। ऋषिमुनि तपस्वीनां ज्ञानभूते तीर्थस्थले प्रयागराजे 44 पश्चात् सनातनसंस्कृतेः बृहत्तमः अलौकिकः दिव्यः भव्यः च महाकुम्भमहोत्सवः समायोज्यमानः अस्ति। यत्र प्रभूतसंख्यायां श्रद्धालुसागरः समागत्य तीर्थस्थलगतं महिमान्वितं न केवलं पुण्यावगाहनं करोति, प्रत्युत संगमतटे कल्पवासे संलग्नानां साधुसज्जनानां सान्निध्यम् अध्यात्मज्ञानं च अवाप्य सन्तृप्तिमपि अनुभवति। आयान्तु महाकुम्भपर्वणः आध्यात्मिकमहत्त्वविषये अथ शरीरात्मनोः सम्बन्धविषये जानीमः साध्वी निरञ्जनज्योतिवर्यायाः आध्यात्मिकविचारान्। तावत् अग्रे सरामः। पर्वतीयक्षेत्रेषु प्रवर्तमानेन हिमपातेन उत्तरभारते शैत्यप्रकोपः अनवरतं जायते एव। दिल्लीम्, उत्तरप्रदेशं, राजस्थानं, बिहारं, झारखण्डं, हरियाणां, पञ्जाबं, चण्डीगढं च समेत्य अनेकेषु राज्येषु शैत्येन सहैव निहारस्य शीतलहर्याः च प्रकोपः प्रवर्तते तराम्। ऋतुविज्ञानविभागेन अद्य असमराज्ये, श्वः मेघालय, नागालैण्ड, मणिपुर, मिजोरम, त्रिपुरा राज्येषु च भीषणनिहारस्य सञ्चेतना प्रसारिता अस्ति। अद्य तावत् अस्माभिः विज्ञापितमेव यत् दिल्ली विधानसभा निर्वाचनमालक्ष्य नामाङ्कनप्रत्यावर्तनार्थम् अन्तिमः दिवसः अस्ति इति। भारतीय क्रिकेट नियंत्रण मंडलेन आगामिन्यै चैंपियन्स ट्रॉफी इति स्पर्धामालिकायै अथ च इंग्लैंड देशं विरुध्य एकदिवसीय स्पर्धामालिकायै 15 सदस्यीयं भारतीयं दलम् उद्घुष्टमस्ति। भारतीयदले जसप्रीत बुमराहः, मोहम्मद शमी, हार्दिक पाण्ड्या इत्येते स्वीयं स्थानमधिप्राप्तुं समर्थाः अभवन्। 15 सदस्यात्मकस्य एतस्य दलस्य नेतृत्वं रोहित शर्मा, अपरतः दलोपनायकत्वेन शुभमन गिल इत्यसौ कार्यभारं निभालयिष्यतः। तावत् मोहम्मद सिराज इत्यसौ एतस्मात् दलात् बहिर्भूतः।
अवधेयास्पदमेतत् यत् इंग्लैंड दलं विरुध्य प्रतीक्षमाणायाम् एकदिवसीयस्पर्धामालिकायां जसप्रीत बुमराह इत्येतस्य स्थानं हर्षित राणा इत्यसौ अवाप्स्यति। इंग्लैंड दलं विरुध्य जायमाना एकदिवसीया स्पर्धा शृंखला आगामिनः फेब्रुवरी मासस्य 6 दिनाङ्कात् प्रारभेत। भारतस्य पुरुषदलं महिलादलं च इतिहासं व्यरचयतां। प्रथमवारं तावत् आयोजितायां खो खो इति विश्वचषकप्रतियोगितायां भारतीयदलाभ्यां विजयः अधिगतः। पुरुषदलेन क्रीडायां गतेः रणनीतेः कौशलस्य च महत्प्रदर्शनं विदधता नेपालदेशीयदलं विरुध्य 54-33 इति अङ्कान्तरालेन विजयः अधिगतः। क्रीडायाम् एतस्यां सर्वश्रेष्ठक्रीडकत्वेन भारतस्य मेहुलः चितः। अपरतः सुयस गार्गेट इत्यसौ सर्वश्रेष्ठप्रहारकः इति पुरस्कारेण सभाजितः। क्रीडायाम् एतस्यां सर्वश्रेष्ठरक्षकत्वेन नेपालदेशीयः रोहितवर्मा अलङ्कृतः। अपरतः महिलादलं तावत् नेपालदलं विरुध्य एव 8-40 इत्यङ्कान्तरालेन तत्र जयं लब्धवत्। एतद्धि वार्ता संस्करणम् अधुना सम्पद्यते। अभिनववार्ताभिः सह पुनः उपस्थास्यामः। तावत् मङ्गलं भूयात्।